ारायणा अखिल गुरो भगवन्नमस्ते नारायणीयम् दशकम् अरबतिरेण्ड् गोवर्धनयागम् कदाचित् गोपालान् विहितमहसंभारविभवान् निरीक्षत्तम् शौरे मघवमदमुध्वंसितुमनाः चानन्नप्येदान् विनयमृदु नन्दादिपशुपान् अपृच्छत् को वायम् जनगभवदाम् उद्यमयिति बाशे नन्दस्त्वाम् सुतननुविदेयो मघवदः महो वर्षे वर्षे सुहयदिश वर्षेण पृथिवी ृणाम् वर्षायत्तम् निखिलमुभजीव्यम् महितले विशेषादस्माकम् तृणसलिलजीव्या हि पशवः इति श्रुत्वा वाचम् पितुरयि दिकेतोन्नो सत्यम् महवचनिता वृष्टिरिदि यद् अदृष्टम् जीवानाम् सृजति खलु वृष्टिम् समुचिताम् महारण्ये वृक्षाः किमिव बलिमिद्राय ददते इदं तावत् सत्यम् यदिह पशवो नः कुलधनम् तदा जीव्यायासौ बलिरचलवर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टाः ननु धरणि देवाशिदितले तदस्तेऽप्याराध्याः इति जगदिद त्वम् निजजना श्रुत्वा बहुमदीयुधास्तेऽभि पशुपाः द्विचेन्द्रानर्छन्दो बलिमददुरुच्छैषिदिभृ यदुप्रादक्षिण्यम् सुवृशमनमन्नादरयुधाः त्वमाधा शैलात्मा बलिमखिल मा वीरपुरदः वोच्चैवम् तान् किमिह विददम् मे निगदिदम् गिरीन्द्रोऽनन्वेषः स्वबलिमु स्वबुषाः अयम् गोत्रो गोत्रद्विषि च कुपिते रक्षिदुमलम् समस्तानित्युक्ताः जगृषुर गोकुलजुषाः परिप्रीदायाः गलु भवतु पेदा व्रजजुषो व्रजम् निशमयन् भवन्दम् जानन्नपि अधिगदज साक्रान्त हृदयः न सेके देवेन्द्रः मनुष्यत्वं यादो मधुभिद विदत्ते चेन्नष्ट स्रदस सदसाम् कोऽपि महिमा तदच्छ शिष्ये पशुबः हतकस्य श्रियमिति प्रवृत्तस्त्वाम् जेदुं सखिलमखवा दुर्मदनिधिः त्वद्धा वासाम् हन्तुम् प्रळयजलदानम् बरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयमब्रेभगमनः प्रदस्तेऽन्यै अन्तर्दहनमरुधाद्यैर्विकसिदो भवन्माया नैव त्रिभुवनपदे मोघयदिकम् सुरेन्ध्यः कुरु दच्छेद् द्विजकरुणया शैलकृपयापि अनातङ्गोऽस्माकम् नियत इति विश्वास्य पशुपान् अहो किन्नायादो गिरिबिदि सञ्जिन्त्य निवसन् मरुद्गेकादीश प्रणुद मुरवैरिन्मम गदान् सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्दा गोविन्दा नारायणा अखिलगुरो भगवन्नमस्ते हरे कृष्णा गुर्वायरप्प नारायण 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 लोका समस्ता सुखिनो लोका समस्ता, सुखिनो लोका समस्ता, सुखिनो भवन् हरे कृष्ण गुरुवायुरप्प